व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य तृतीयपादस्य विचारः चलति। तत्रापि तशिलादिष्वाकृत्वशुचः इति सूत्रविषये विचारः भवति। अनन्तरमद्य क्यङ्मानिनोश्च न कोपधायाः स्वाङ्गाच्चेतः एतेषां सूत्राणां विषयेपि विचारः यथासमयं भवितुमर्हति। अद्य तावत् यः विचारः चलति तावत् तशिलादिष्वाकृत्वशुचः यतो एतत् सूत्रं तशिलादिषु आकृत्वशुचः इति प्रत्ययेषु परेषु स्त्रीप्रत्ययस्य पुंवद्भावः भवति। अत्र तस्मिन् प्रसंगे भाष्याढे तद्धिते इति वार्तिकं पठितमासीत्। यस्मिन् विषये विचारः सञ्जातः यत्र ढ प्रत्यय भिन्ने तद्धिते परे भ संज्ञकस्य पुंवद्भावः वक्तव्यः। हस्तिनानां समूहः हस्तिकम् अत्र तस्य समूहः इति सूत्रेण अत्र ठक् प्रत्ययः भवति। तेन हस्ति ठक् इत्यत्र ठ इत्यस्थाने ठस्यिक इति इकादेशे हस्ति अक इत्यवस्थायां प्रभसंज्ञायां जातायाम् अत्र यसित् इति सूत्रेण हस्ति घटकस्य इकारस्य लोपयाद् वृद्धौ सत्यां हास्तिकम् इति रूपं जायते। अत्र एवं स्वरूपम् अत्र भवति। यदा अत्र ठक् प्रत्ययः भवति गादेशः भवति यतोहि हस्ति इति शब्दः नास्ति, हस्तिनी इति शब्दः वर्तते। तो हस्तिनी इक इत्यवस्थायां पूर्वम् अनेन सूत्रेण पुंवद्भावः भवति। तेन हस्तिन इति स्वरूपं जायते। हस्ति हस्ति हस्तिन इति। अनन्तरम् अत्र तद्धिते प्रत्यये भाष्याढे तद्धिते सूत्रेण टीलोपे कृते सति आदिवृद्धौ सत्यां हास्तिकम् इति रूपं भवति। अतएव अत्र कैयटः कथयति यद्यत्र पुंवद्भावः न स्यात् हस्तिनी शब्दस्य यसेत् च इति लोपे कृते तस्य स्थानविद्भावात् असिद्धवत्राभावात् इत्यसिद्धत्वाच्च न तदिति टिलोपो न स्यात् पुंवद्भावः विधीयेत्। ठक् छठोश्च इत्यनेन न अत्र पुंवद्भावः भवति। छसा सहचरितस्य ठकः गृह्णात्। अतः अत्र भिन्नः एव ठक् अत्र उच्यते। तो एवं रूपेण अत्र विचारः प्रवर्तितः। अत्र टिलोपः भवति नस्तद्धिते सूत्रेण नान्तस्य भस्य टस्य टेर्लोपः स्यात् इति सूत्रस्य अर्थः तेन वत्र जायते। शयिनेयः इति यः प्रयोगः अत्र दत्तः अढ इति किं शयिनेयः रोहिणेयः। अत्र शेन शब्दः शेत इति शब्दः रोहित इति शब्दः एतौ उभौ अपि शब्दौ रंगवाचिनौ भवतः। अतः वर्णादनुदात्तातनः इति सूत्रेण अत्र ङी प्रत्यये तकारस्य नकारादेशे अत्र शेनी इति रोहिणी इति भवति। अत्र शेनी नाम समूहः रोहिणी नाम समूहः इति विग्रहे अत्र ढ प्रत्यये कृते सति अत्र स्त्रीभ्यो ढक् इति ढक् प्रत्ययः भवति। अत्र ढ इत्यस्थाने ए इति आदेशः तस्मिन् परे अत्र
अनेन सूत्रेण पुंवद्भावः चेत अत्र अढः इति कथनं न स्यात् तर्हि अनेन सूत्रेण अत्र पुंवद्भावः स्यात् पुंवद्भावे सति शयनेयः रोहिणेयः इति रूपं भवितुमर्हेत् किन्तु तथा न अढः इत्युच्यते तेन अत्र किं भवति अत्र पुंवद्भावः अनेन सूत्रेण न जायते फलतः अत्र किं भवति अत्र इकारस्य लोपे शयनेयः रोहिणेयः इति रूपं भवति प्रश्नः भवति चेत् अत्र पुंवद्भावः स्यात् तर्हि कथं भूतं रूपं भवेत् तर्हि पुंवद्भावः स्यात् अत्र ङीपः निवृत्तौ संयोग संनियोगशिष्टः अत्र नकारादेशोऽपि निवर्तितः स्यात् फलतः अत्र रोहिति शब्दः शेत इति शब्दः तस्मात् तत्र ढक् प्रत्यये कृते सति शैतेयः रौहितेयः इति रूपं स्यात् न तु शयनेयः रोहिणेयः इति इत्येव अत्र भिन्नं स्वरूपम् एतस्य अत्र जायते अत्र कश्चन विचारः शयनेयः रोहितेयः इत्यत्र नागेशभट्टस्यापि वर्तते नागेशभट्टः कथयति रोहितेयः इति यत् प्रतीकं वर्तते कैयटस्य तं प्रतीकमादाय अत्र पुंवद्भावेन ङीप नकारयोः निवृत्तेः रोहितेयः इति रूपं भवति न च भाष्याढे तदिति इत्यत्र सिद्धश्च प्रत्ययविधौ इत्यर्थस्य बहुपु इत्यादि सूत्रस्थ भाष्ये उक्तत्वेन प्रत्ययोत्पत्तेः पूर्वमेव पुंवत्वे स्त्रीबुढग इत्यस्य अप्रवृत्तौ रोहितिः इति स्यात् इत्यापादानम् उचितं वाच्यम् इति कश्चन कथयति तत्रोच्यते दोषप्रदाने तात्पर्येण तदनपेक्ष इदम् उक्तम् इति न दोषः इत्याहुः अग्रे तावत् विचारः भवति न च श्वेत रोहितयोः शुभ्रादिषु पाठः इति कैयटादयः तथा सति शेनी रोहिणीभ्याम विलिंग विशिष्ट परिभाषया परत्वात् तस्यै प्रवृत्तौ स्त्रियां यो ढः विहितः इति सिद्धान्ते पुंवत्वापत्तौ शयनेय रोहिणेय योः असिद्धिः एव स्यात् इति एवं रूपेण अत्र दत्तम् तत्र एतद्विषये अत्र नागेशः कथयति अग्नेरिति प्रतीकमादाय अग्ने इति प्रतीकं कुत्र वर्तते यत्र ग्रहणम् एतस्य अत्र कृतं वर्तते तत्र अत्र एतस्य विषये अत्र प्रयोगः भवति यदि अढः इत्युच्यते अग्नायी देवता अस्य स्थाली पाकस्य आग्नेय स्थाली पाकः अत्र न प्राप्नोति इति अत्र एवं प्रतिपादनं वर्तते तद्विषये अग्नेरिति प्रतीकमादाय अत्र कथयति यतोहि अग्नेर्ढग इति सार्वत्रिक अत्र अग्निकलिभ्यां ढग वक्तव्यः इति वार्तिकेन अत्र ढक् प्रत्ययः भवितुमर्हति इति त्याशेन अत्र उक्तं वर्तते न चास्य पुंसि अग्नित्वं प्रवृत्तिनिमित्तम् अस्य पुंसि अग्नित्वं प्रवृत्तिनिमित्तं नास्ति स्त्रियां तु अग्निसम्बन्ध एव प्रवृत्तिनिमित्तैके भाषित पुंस्कत्वाभावात् कथं पुंस्त्वम् इति वाच्यम् इति प्रश्नः भवति तदा उच्यते शक्तावच्छेदकारोप एव लक्षणा इत्यर्थस्य पुंयोगाख्यायाम् इति सूत्रभाष्ये उक्तत्वेन अत्र दोषः न भवति गंगादिशब्दासु तटादिरूपं लक्ष्यमपि शास्त्रीयं स्त्रीत्व विशिष्टमेव अभिदधाति इति न कदाचिदपि ते भाषित पुंस्काः इति अर्थात गंगादिशब्दः न भवितुमर्हति अग्निशब्दस्तु तथा भवति इति विचारे एवं अत्र
कैयटेन नागेशेन प्रतिपादितम्। अत्र अग्नायी देवता अस्य स्थालीपाकस्थिति आग्नेयः स्थालीपाक अत्र स्थितिभ्यो ढक् इति ढक् प्रत्ययः भवति। अत्र पुंवद्भावनः प्राप्नोति इति प्रश्नः अढ इत्युच्यमाने इति प्रश्नः जातः। इह च प्राप्नोति कौण्डिन्यः सापत्नः इति। अत्र दोषः अत्र दत्तः। कौण्डिन्यः पत्यम् इति कौण्डिन्यः गर्गादिभ्यो यञ् सूत्रेण अत्र यञ् प्रत्ययः भवति। पुंवद्भावे सति कौण्ड्यः इति रूपं जायते। सपत्नी शब्दात् अणि सापत इति प्राप्नोति इति आशयेन इत्थमुक्तं वर्तते। एतद् विषये पुनः अत्र अपरः आक्षेपः भवति। यदि पुनः अनपत्ये इत्युच्यते नैवं शक्यम् इह न स्यात् गर्गायण्या अपत्यं माणवकः गार्गो जाल्मः। अर्थात अनपत्ये इति चेत् भवति। अत्र भाष्याढे तद्धिते नपत्ये इति एवं रूपं स्वरूपं स्यात्। तथा अपत्य विषये दोषः अनपत्य विषये दोषः नास्ति। यत्र अढे इत्यपनी अनपत्ये इत्युच्यमाने अर्थात भाष्याढे तद्धितेऽत्र भाष्यानपत्ये तद्धिते इति चेत् स्वरूपं स्यात्। तर्हि अत्र एतस्मिन् विषये दोषः भवति। गार्गण्याः अपत्यं माणवकः गार्गो जाल्मः। अत्र पुंवद्भावः न स्यात्। अत्र गोस्त्रिया कुसनेण च इति सूत्रेण अत्र णे अपत्य प्रत्यये पुंवद्भावः न प्राप्नोति। तर्हि किं करणीयम्? भाष्यकारः कथयति अस्तु तर्हि अढ इत्येव वक्तव्यम्। भाष्याढे इत्येव कथनीयम्। तर्हि कौण्डिन्यः सापत्नः अनयोः सिद्धिः कथं स्यात्? उच्यते कौण्डिन्ये निपातनात् सिद्धम्। अत निपातनात् सिद्धं भवति। क्व निपातनं वर्तते? तो आगस्त्य कौण्डिन्ययोः इति सूत्रं वर्तते। तत्र आगस्त्य इति कौण्डिन्य इति निपातनात् तत्र प्रयोगः कृतः वर्तते। तेन तस्य ग्रहणं भवितुमर्हति। सापत्न विषये किं करणीयम्? उच्यते सापत्नः प्रकृत्यन्तरत्वात्। अत्र सपत्न शब्दः प्रकृत्यन्तर माने भिन्ना काचन प्रकृति सपत्न इति वर्तते। पुनः प्रश्नः भवति अग्नायी देवता इत्यस्य स्वरूपं कथं सिद्ध्येत? तदा उच्यते कथम अग्नायी देवता अस्य स्थालीपाकस्य आग्नेयः स्थालीपाकः इति। तर्हि अनयोः सिद्धिः कथं स्यात्? यतोहि अत्रापि पुंवद्भावे सत्येव आग्नेयः स्थालीपाकः इति रूपं जायते। तदा उच्यते अस्तु तर्हि अनपत्ये इत्येव वक्तव्यम्। तर्हि गार्गः जाल्मः इत्यस्य सिद्धिः कथं स्यात्? तदा उच्यते गार्गाग्नेयौ न संवदेते कर्तव्यः अत्र यत्नः। अत्र कस्य अत्र यतोहि अत्र गार्गः जलम् इत्यत्र गार्गः शब्दः अपि साधनीयः। एवं आग्नेयः स्थालीपाक इति आग्नेयः शब्दः अपि साधनीयः। आग्नेयः इति शब्दः तत्र तावत् ढक् प्रत्ययान्तः। भाष्याढे तद्धिते अढे इत्युच्यमाने अत्र पुंवद्भावः न स्यात्। अनपत्ये इत्युच्यमाने गार्ग्यायण्याः अपत्यं माणवकः गार्गो जाल्मः इति न प्रयोगः सिद्धः स्यात्। तर्हि कश्चन एवं भूतः नियमः कल्पनीयः यत् उभयोः प्रयोगयोः सिद्धिः भवितुमर्हेत्। अतएव अत्र भाष्यकारः कथयति कर्तव्यः अत्र यत्नः। कथं भूतः यत्नः कर्तव्यः इति विषये अत्र कैयटः समादधाति। स्त्रियां यः ढः विहितः स्त्रीभ्यो ढक् इति सूत्रेण स्त्रीलिङ्गात् ढक् प्रत्ययः भवति इत्यनेन तत्र पुंवद्भाव अप्रतिषेधः। अर्थात् स्त्रियो ढक् इति सूत्रेण विहितः यः ढक् प्रत्ययः तस्मिन् परे पुंवद्भावस्य निषेधः न भवति। तत्र पुंवद्भावः भवति। किन्तु अग्नेर्ढक् इत्यस्मिन् विषये अत्र पुंवद्भावस्य प्रवृत्तिर्
न भवति इति एवं रूपेण अत्र कल्प्यते। स्त्रियो योढा विहितः स्त्रीबुढक इत्यनेन तत्र पुंवद्भावस्य अप्रतिषेधः यत् तु अग्रे ढग इत्यस्मिन् विषये तदा अत्र तस्य प्रतिषेधः न भवति न तु अग्ने ढक इत्यस्मिन् इति व्याख्या एवं व्याख्यानम् अत्र क्रियते तेन न कुत्रापि दोषः भवति इति अत्र समाहितम्। अग्रे तावत् वार्तिकं भवति ठक् छषोश्च। ठक् छषोश्च पुंवद्भावो वक्तव्यः। ठक् प्रत्यये छस् प्रत्यये च परे स्त्री प्रत्ययान्तस्य पुंवद्भावः भवति। यथा भवत्याः छात्राः भावत्काः अत्र भवति शब्दात् अत्र ठक् प्रत्ययः भवति। अत्र पुंवद्भावे सति अत्र ठकः स्थाने को इति आदेशे अत्र भावत्कः इति रूपं भवति। एवं भवदीयः इति रूपं भवति। भवदीयः भवतः छात्रः भवदीयः अत्रापि पुंवद्भावे सत्येव छस् प्रत्यये सति एवं रूपं निष्पद्यते। अत्र प्रश्नः भवति ठक् छषोस्त इत्यत्र ठक् ग्रहणस्य का आवश्यकता? किमर्थं ठक् ग्रहणं? न इके कृते अजादौ इत्येव सिद्धम्। अत्र न इके कृते अजादौ इत्येव सिद्धम् अर्थात इके कृते अत्र अजादौ इत्यनेन सिद्धं न भवितुमर्हति। अतएव अत्र ठक् ग्रहणं क्रियते। उच्यते नैव शक्यम्। अर्थात भवान् कथयते अजादौ इत्येव सिद्धं नैके कृते अजादौ इत्येव सिद्धम् अतः अत्र ठक् ग्रहणं क्रियते तदा उच्यते नैव शक्यम्। कथम् अजादि लक्षणे हि मातिथिकादिवत् प्रसंगः। अत्र अजादि अर्थात असमानाधिकरणार्थम एतत् वर्तते। तात्पर्यमिदमस्ति। अजादि लक्षणे हि मातिथिकादिवत् प्रसंगः। अजादि लक्षणे हि मातिथिकादिवत् प्रसज्येत। कथम मथितम अत्र मातिथिका हि रूपं कथं सिद्ध्यति? मथितम पर्ण्यम अस्य इति विग्रहे अत्र मथित शब्दात् ठक् प्रत्ययः अत्र मथित घटक तकाराकारस्य लोपे आदिवृद्धौ सत्यां मातिथिका इति रूपं भवति। अतएव अत्र मातिथिका इत्यत्र अकार लोपे कृते तान्तात् इति कदेशः न भवति एवं इहापि न स्यात् इति मत्वा अत्र प्रश्नः। अर्थात अत्र ठकः स्थाने कदेशः कदा भवति? यदा सः तकारान्तस्य ईसुस्तात् तात् कः सूत्रेण ठकः स्थाने क इति आदेशः। तो छसः सित्वात् तत्र सिति च इति पदसंज्ञा विधानात् अत्र भवसंज्ञा न स्यात् अतः तत्र दोषः। अत्र ठस्य वर्णमात्रस्य स्थानित्वे अलविधित्वात् स्थानिकत्वाभावात् संघातस्य स्थानिकत्वे सन्निपात परिभाषा उपस्थानात् अत्र तान्तात् इति आदेशः न भवति इति प्रतिपादितवान् कैयटो। तो एवं भूतः विचारः अत्र सूत्रे भाष्यकारेण कैयटेन नागेशेन च विहितः। अधुना अपरं सूत्रं वर्तते क्यङ्मानिनोश्च। क्यङ्मानिनोश्च इति सूत्रं कथयति क्यङ् प्रत्यये परे मनिन् प्रत्यये परे च स्त्रियां भाषित पुष्कादनुं पुंवद् भवति। स्त्रियां यद भाषित पुष्कम अनु उंग्रहितं स्त्री प्रत्यांतं तत्पुंवद् भावं रूपं लभते। यथा एनी इव चरति इति एतायते शेनी इव आचरति इति शेनायते। आत्मानं दर्शनीयं मन्यते दर्शनीयमानि। दर्शनीय मानिनी यम अस्याः। यम आत्मानं दर्शनीया मन्यते दर्शनीय माननीयम अस्याः। तो अत्र एनी इव आचरति इति विग्रहे अत्र एनी स्त्रीत्यस्त्रीपान्त शब्दात् अत्र
क्यं प्रत्ययः भवति। एवं शेनायते इत्यत्राप्यते। अत्र क्यं प्रत्यय परे अन्य सूत्रेण पुंवद्भावे सति एतायते शेतायते इति रूपं भवति। एवं मानिनि प्रत्यय परे आत्मानं दर्शनीयां मन्यते या सा दर्शनीय मानिनी इति रूपं भवति। अत्र दर्शनीय मानिनी इत्यत्र दर्शनीया आत्मानं दर्शनीयां मन्यते इति विग्रहः। अतः दर्शनीया इत्यत्र मानिनी प्रत्यय परे अत्र पुंवद्भावे सति दर्शनीय मानिनी यम अस्याः एव भवति। मानिनो ग्रहणम् अस्त्यर्थ। वस्तुतः मानिनः ग्रहणं वर्तते यः स्त्रीलिङ्गः नास्ति तद् वर्तते अस्त्यर्थं स्त्रीभिन्नार्थम् असमानाधिकरणार्थं च समानाधिकरण भिन्नार्थम्। ये तु दर्शनीयम् आत्मानं मन्यते दर्शनीय मानिनी इति पूर्वेण इव सूत्रेण एतत् सिद्ध्यति। अत्र एतत् सूत्रस्य आवश्यकता नास्ति। एवं भूतः विचारः अत्र एतस्मिन् सूत्रे कैयटेन विहितः वर्तते। भाष्यकारः अपि अत्र किञ्चित् कथयति। सः प्रथमम् इमं प्रश्नम् एव उपस्थापयति यत् क्यं मानिनोश्च इति सूत्रे मानिन ग्रहणं किमर्थं वर्तते। यतो स्त्रीलिंगे समानाधिकरण उत्तरपदे परे पूर्वेण इव सिद्धत्वात् तथा स्त्रियाभाषित पुंस्कधनु इत्येव सूत्रेण सिद्धत्वात् यथा दर्शनीयम् आत्मानं मन्यते दर्शनीय मानिनी देवदत्ता इति भवति। एवं अत्र हि एकस्या एव कर्मत्वात् कर्तृत्वाच्च अत्र समानाधिकरणम् अस्ति तर्हि अत्र किं स्यात् इति मत्वात्र प्रश्नः। एतस्य समाधानं पूर्वं वार्तिककारः वार्तिकेन कथयति। मानिन ग्रहणम् अस्त्यर्थम् असमानाधिकारणार्थं च। मानिन ग्रहणं क्रियते किमर्थम् अस्त्यर्थम् अर्थात् स्त्रीलिंग भिन्न विषयार्थम् असमानाधिकारणार्थं। यत् समानाधिकरणं नास्ति तत्रापि भवति। यथा अस्त्यर्थं तावत् आत्मानं दर्शनीयां मन्यते देवदत्ता देवदत्तो यज्ञदत्तां दर्शनीयमानी अयम् अस्याः। एवं रूपेण अत्र अस्त्यर्थ विषये अपि पुंवद्भावः स्यात्। एतदर्थम् एतत् सूत्रम् एतस्य उदाहरणम् अत्र दत्तं वर्तते। असमानाधिकरणार्थं दर्शनीयां मन्यते देवदत्तां यज्ञदत्ता दर्शनीयमानिनी इयम् अस्याः इति अत्र असमानाधिकरणे सामान्यधिकरणं तत्र नास्ति। तो एवं विचारः कश्चन अत्र भाष्यकारेण तस्मिन् सूत्रे विहितः। अधुना सूत्रं वर्तते न कोपधायाः। न कोपधाय इति सूत्रस्य तात्पर्यं किमस्ति तद्विषये अत्र वृत्तिकारः पदमञ्जरी क्षम्यतां तत्र काशिकाकारः कथयति न कोपधायाः। कोपधायाः स्त्रियाः पुंवत् भावः न भवति। अर्थात् यस्मिन् शब्दे उपधायां ककारः वर्तते तथा भूतः स्त्री प्रत्ययान्तः शब्दः पुंवत् भावं न लभते। यथा पाचिका भार्या यस्य। अत्र पाचिका इति शब्दः वर्तते। उत्सर्जन इति तत्र भवति उत्सर्जनत्वं भवति। तर्हि अत्र एतस्य ह्रस्वः कथं भवति। एवं कारिका भार्या यस्य मद्रिका भार्या यस्य वृजिका भार्या यस्य मद्रिका भार्या अस्य। अत्र कोपथ शब्दः भवति। पाचिका शब्दः कारिका शब्दः मद्रिका शब्दः वृजिका शब्दः एवं कल्प प्रत्ययान्तः शब्दः। मद्रिका कल्पः वृजिका कल्पः मद्रिकायते वृजिकायते मद्रिकामिनी
मद्रिकाम आत्मानं मद्रिकाम मन्यते, आत्मानं रजिकाम मन्यते, आत्मानं विलेपिकाम मन्यते इति विग्रहे अत्र सर्वत्र मानिन् प्रत्यय कृते सति एतानि उदाहरणानि सिद्ध्यन्ति। कोपध प्रतिषेधे तद्धित वू ग्रहणं कर्तव्यम्। कोपध प्रतिषेधे तद्धित वू ग्रहणं, तत्र वू इति वू ग्रहणं करणीयम्। वू ग्रहणम् इत्यस्य तात्पर्यं किं भवति? तद्धितस्य यः ककारः एवं भूय इति प्रत्ययस्य यः ककारः तस्य अत्र ग्रहणं भवति। तद्धित वू ग्रहण इत्यस्य तात्पर्यं भवति। तेन किम् आयाति? तस्मात् भिन्नः यः कोपधः शब्दः तस्य ग्रहणं न भवति। यतः पाकभार्या, अत्र पाकभार्या इत्यत्र भवति। पाकाभार्या, भेकाभार्या, पाकाभार्या यस्य, अत्र पाक शब्दः प्रथम वयोवाच्यः। जय श्री राम। ततः गीपबाधः अजादित्वात् तत्र टाप् जायते। तो एवं एतस्य सूत्रस्य विषये विचारः अत्र वर्तते। भाष्यकारः अत्र कथं प्रतिपादित तावत् वयं पश्यामः। नकोपधा इति सूत्र विषये भाष्यकारः कथयति किमिदम् एवं आद्यनुक्रमण आद्यस्य योगस्य विषये आहुष्यत् पुंवद्भाव मात्रस्य, अर्थात इदं यत् शास्त्रं नकोपधायाः निषेध शास्त्रं वर्तते, तो आद्यनुक्रमणम् अर्थात आद्यस्य शास्त्रस्य निषेधं विदधाति। आद्यस्य योगस्य विषये एतद् वर्तते। आयुषुत् पुंवद्भाव मात्रस्य विषये वर्तते। यानि यानि सूत्राणि पुंवद्भाव विधायकानि वा सन्ति तेषां समेषामपि कृते वर्तते इति प्रश्नः। तत्र उच्यते यदि आद्यस्य योगस्य विषये वर्तते तर्हि माध्यमिकीयाः शालूकिकीयाः अत्र न प्राप्नोति। तदा उच्यते अत्र विधिरपि अत्र न सिद्ध्यति। कथं? यतो हि भाषित पुंस्कः तत्र भवेत्। भाषित पुंस्कात् अनुङ् इत्युच्यते। न हि एतद् भाषित पुंस्कात् अनुङ् वर्तते, अतः अत्र दोषः नास्ति। माध्यमिकी शालूलिकी एतौ उभौ शब्दौ भाषित पुंस्कादनु इति स्वरूपं न धारयतः, ततः ततः एतानि कार्याणि न भवन्ति। एवं अत्र विचारः समायातः। एवं विलेपिकायाः धर्मं वैलेपिकं विधिश्च सिद्धो भवति प्रतिषेधश्च प्राप्नोति। विधिः अपि सिद्धिः भवति, प्रतिषेधः प्राप्नोति। अत्र शालूकानि विद्यन्ते अस्याम्। अत्र भूयिषण कठजरि इति सूत्रेण अत्र क प्रत्ययः। शालूकिकायां भवः इत्यत्र वृद्धादके कान्तात् खोपधात् इत्यनेन छ प्रत्ययात् तेन शालूकीया इति भवति। एवं विचारः प्रवर्तते। अग्रे तावत् उच्यते ये तर्हि विलेपिकायाः धर्मं वैलेपिकं विधिश्च सिद्धः भवति प्रतिषेधः न प्राप्यते। विधि स्यात् परन्तु प्रतिषेधः न स्यात्। अत्र किं करणीयम्? अत्र वैलेपिकम् इति अणमहिषादिभ्यस् इति सूत्रेण अत्र अण् प्रत्ययान्तः अयं शब्दः वर्तते। विलिपिकशब्दात् अत्र कार्यं वर्तते। एवं अग्रे तावत् एतद्विषये अपरः विचारः प्रवर्तते। कश्च अपरः विचारः? अथ पुंवद्भावमात्रस्य विषये हस्तनीनां समूहः अस्तिकं जातिलक्षणः पुंवद्भाव प्रतिषेधः प्राप्नोति। जातिरविषादेवपधाति सूत्रेण अत्र जातिलक्षणः पुंवद्भावस्य प्रतिषेधः भवति। एवं तर्हि न कोपधायाः इत्ययं योगः पुंवद्भावमात्रस्य विषये प्रवर्तते, न केवलम् एकत्रैव। ततः उक्तम् एवं आद्यनुक्रमणम् आद्यस्य योगस्य विषये वर्तते। आद्यनुक्रमणम् आद्यस्य योगस्य विषये वर्तते। अर्थात् प्रयोग मूलात् व्याख्यानात्
यादृशाः विषयाः तत्र प्रवृत्ताः सर्वस्य विषये तत्र पुंवद्भाव कार्यं भवति। अग्रे तावत् वार्तिकं वर्तते अत्रैव कोपधः प्रतिषेधे तद्धित वुग्रहणम् इति वार्तिकं स्मृतमासीत् काशिका ग्रन्थे। अत्र तथा भवति। कोपधः प्रतिषेधे तद्धितस्य यः ककारः वश्च वकारश्च इति यः तस्य ग्रहणम् अत्र करणीयम्। एवम् एतद्विषये कथितमस्ति यत् कोपधः प्रतिषेधे यः ककारः वोश्च यः ककारः सोऽपि ककारः कस्य भवति भूय प्रत्ययस्य भवति गुण प्रत्ययस्य भवति यानी भू इत्यस्य भवति तस्यैव एकादेशः। एवम् अत्र प्रयोगः अपि दत्तः कोपधः प्रतिषेधे तथितस्य यः ककारः तत्र वू इत्यस्य स्थानिका तस्य ग्रहणं भवति। योर्नाकौ इत्यनेन अख कृते यादृशं स्वरूपं जायते तत्र प्रवृत्तिः तस्य भवति। यत्र तथा भूतं स्वरूपं नास्ति तत्र एतस्य सूत्रस्य प्रवृत्तिर्न भवति। यथा पाकभार्या भेकभार्या अत्र योग विभागस्य क्षमतां तत्र अत्र कार्यं न करोति तस्य स्वरूपस्य अभावात्। तो एवं अत्र पाकभार्य विषये यदि पाक शब्दः प्रथमवयोवाची तदा ङीपपवादः अजादित्वात् तत्र टाप् प्रत्यये पाकाभार्या यस्य इति पाकभार्यः भेकाभार्या यस्य इति भेकभार्यः एवं रूपेण अत्र पुंवद्भावस्य अत्र निषेधः भवति। अत्र इत्थम् अत्र विषयः विचारितः। अग्रे तावत् अपरं सूत्रं वर्तते स्वाङ्गाच्चेतः। स्वाङ्गाच्चेतः इति सूत्रविषये अत्र प्रतिपादयति तावत् काशिकाकारः स्वाङ्गात् उत्तरः यः ईकारः तदन्तायाः स्त्रियाः न पुंवद् भवति अर्थात् पुंवद्भाव तस्य प्रतिषेधं शास्ति तत्र अमान्य परतः मानिनि भिन्ने प्रत्यये परतः इत्यर्थः। देशकेशी भार्या दीर्घा केशाः यस्याः भार्यायाः सा देशकी दीर्घकेशी। अत्र एतद्विषये अत्र दीर्घकेशी भार्या इत्युदाहरणम् अत्र दत्तम्। अपरं दीर्घकेशी पाशा इति उदाहरणं दत्तं। दीर्घाः केशोपाशाः यस्याः सा दीर्घकेशोपाशा। यस्य लक्षणाः श्लक्षणाः केशीपाशाः यस्याः सा श्लक्षणकेशीपाशाः दीर्घाः केशाः इव दीर्घान् केशान् अनुकरोति दीर्घकेशीयते लक्षणकेशीयते रूपेण सूत्रम्। अग्रे तावत् अत्र उच्यते एतद्विषये यत् अत्र स्वांग शब्दस्यैव ग्रहणं भवति। स्वांगात् इति किं पटुभार्या पट्टी भार्या अत्र पटु शब्दः स्वांगवाची नास्ति। केश शब्दः स्वांगवाची वर्तते केश शब्दोऽपि वर्तते शब्दः। अतः अत्र एवम् उक्तं स्वांगाच्च ईतः ईकारात् स्वांगात् उत्तरः यः ईकारः तदन्तायाः स्त्रियाः ईकारान्तः यः स्त्री प्रत्यान्तः शब्दः तस्मात् परः अत्र स्थितिः वर्तते। ईति किम् अकेशभार्या अमानिनी किं दीर्घ केशमानिनी। तो एवं एतानि उदाहरणानि अत्र काशिका ग्रन्थे दत्तानि। एतद्विषये अत्र
भाष्यकारः एतदेव विचारयति यत् स्वाङ्गात् चेतोः माने स्वाङ्गात् चेतः अमानिन इति वक्तव्यम्। अर्थात स्वाङ्गवाचकात् शब्दात् अमानिनि अर्थे एव अत्र पुंवद् भावः निषिध्यते। यापि यथा भवत् दीर्घमुखमानी श्लक्षणमुखमानी यजमानिनी। तो एवं एतद्विषये अत्र उच्यते स्वाङ्गात् चेतो अमानि स्वाङ्गात् चेतो अमानि इति वक्तव्यम्। इहापि स्यात् दीर्घमुखमानि श्लक्षणमुखमानि इत्यत्रापि स्यात्। दीर्घमुखम् आत्मानं मन्यते दीर्घमुखमानि, श्लक्षणमुखम् आत्मानं मन्यते श्लक्षणमुखमानि। अत्र मानि प्रत्ययः भवति। यदि अमानिनी इत्युच्यते दीर्घमुखमानि लक्षणमुखानि इति न सिद्ध्यति। अतः अमानिनी इति रूपं नास्ति, मानिनी इत्येव। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य ग्रहणे इति रीत्या एतस्य ग्रहणं भवति। इत्थम् एतदपि सूत्रम् अत्र भगवता भाष्यकारेण व्याख्यातम्। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।